न विलक्षणत्वादस्य तथात्वञ्च शब्दात्। इदं पूर्वपक्षसूत्रम् इत्युक्ते सर्वात्मना पूर्वपक्षसूत्रम्। इतः परं पूर्वपक्षसूत्राणि भवन्ति, आरम्भे एव भवन्ति। एतावत्पर्यन्तं तथा नासीत्। अस्ति, इतः परं बहु अस्ति। इतः प्राग् नासीत्। अस्ति परन्तु प्रथमतः नासीत्, आरम्भे नासीत् तावदेव। अनन्तरं तु आसीदेव, नास्ति वा? पश्यामः, स्यादिति भाति। ब्रह्म अस्य जगतः निमित्तकारणं प्रकृतिश्च इत्यस्य पक्षस्य आक्षेपः स्मृतिनिमित्तः परिहृतः, तर्कनिमित्तः इदानीम् आक्षेपः परिह्रियते। स्पष्टं, संगतिः निरूपिता। समन्वयप्रतिज्ञा कृता प्रथमाध्याये, तदुपरि स्मृतिनिमित्तः आक्षेपः उद्भावितः, सः परिहृतः। इदानीं तर्केण यदा सः समन्वयः आक्षिप्यते तस्य परिहारो वक्तव्यः इति अग्रिमानि अधिकरणानि आरभ्यन्ते। कुतः पुनः अस्मिन् अवधारिते आगमार्थे तर्कनिमित्तस्य आक्षेपस्य अवकाशः? शङ्का क्रियते। आगमार्थे अवधारिते सति वेदवाक्यार्थः यदा अवधारितः निर्णीतः, इतः परं तर्कनिमित्तस्य आक्षेपस्य अवकाशः एव नास्ति। इत्युक्ते कश्चित् अस्तु आक्षेपः, सः किमर्थं परिह्रियते? दुर्बलत्वादेव उपेक्ष्यते तावदेव। तर्कनिमित्तः खलु आक्षेपः इति कृत्वा तर्कस्य अत्र अनादर्तव्यत्वादेव तर्कनिमित्तस्य आक्षेपस्य सम्भवेपि तस्य परिहारो नावश्यकः, परिहाराय यत्नो नावश्यकः इति। ननु धर्मे इव ब्रह्मण्यपि अनपेक्षः आगमो भवितुमर्हति? ननु इति उपरि प्रश्नो न, तस्यैव उपपादनं। खलु इत्यर्थे ननु। धर्मे इव ब्रह्मण्यपि अनपेक्षः आगमो भवितुमर्हति खलु? यतः इदं ब्रह्म वेदान्तैकवेद्यमित्युच्यते, धर्मोपि चोदनालक्षणः श्रुत्यैकवेद्यः। श्रुत्यैकवेद्ये धर्मे श्रुत्या किञ्चित् उपदिष्टं यदा, तदा एवं वा तथा वा अन्यथा वा इति विकल्पयितुं न शक्यते। तथैव कर्तव्यम् इति यदा उपदिष्टं, तत्र अङ्गानि अदृष्टद्वारा फलजनकानि उपदिश्यन्ते, तदा एवं क्रियमाणे सति अदृष्टं वा अन्यथा क्रियमाणे सति अदृष्टं वा इति तु वयं के वक्तुं शक्नुमः, प्रभवामः। तस्मात् तर्कः सर्वोपि कुत्र प्रवेशनीयः इत्युक्ते वाक्यतात्पर्यनिर्णयाय प्रवेशनीयः। निर्णीते वाक्यार्थे पुनः तर्कनिमित्तस्य आक्षेपस्य अवकाशो नास्ति। निर्णीते वाक्यार्थे, वाक्यार्थे एव कः इति यदा निर्णयो न भवति तदा तर्काः क्रियन्ताम्। एतदुद्दिश्य एतद्विधीयते वा, एतदुद्दिश्य एतद्विधीयते वा इति तत्र वाक्यभेदो भवति वा इत्यादि चर्चा क्रियताम् निर्णयपर्यन्तम्। अयमेव वाक्यार्थः इति निर्णीते सति पुनः तदनुष्ठेयं तावदेव। तदुपरि पुनः तर्कस्य अवकाशः यथा नास्ति तथा अत्रापि आगमार्थे निर्णीते पुनः तर्कनिमित्तस्य आक्षेपस्य अवकाशो नास्ति। ब्रह्मणः अपि वेदान्तैकवेद्यत्वात् इति शङ्कते। कुतः पुनः अस्मिन् अवधारिते आगमार्थे तर्कनिमित्तस्य आक्षेपस्य अवकाशः? ननु धर्मे इव ब्रह्मण्यपि अनपेक्षः आगमो भवितुमर्हति इति उच्यते। भवेदयमवष्टम्भः यदि प्रमाणान्तर अनवगाह्यः आगममात्रप्रमेयः अयमर्थः स्यात् अनुष्ठेय इव धर्मः, अनुष्ठेयरूप इव धर्मः। तत्र किञ्चित् वैलक्षण्यमस्ति इति वदति। ब्रह्मतत्त्वनिर्णये धर्मतत्त्वनिर्णये च किञ्चित् वैलक्षण्यमस्ति। अत्र तु श्रवणानन्तरं मननम् इति किञ्चित् अधिकम् अपेक्ष्यते। तत्र श्रवणमेव, श्रवणम् अनन्तरम् अनुष्ठानं तावदेव। श्रवणं नाम केवलं श्रवणमिति न, तात्पर्यनिर्णयपर्यन्तं व्यापारः, वाक्यतात्पर्यनिर्णयपर्यन्तं व्यापारः तत्र अपेक्ष्यते धर्मविधायकेषु वाक्येषु। वाक्यतात्पर्यनिर्णीते अनन्तरं
यः धर्मापेक्षी पुरुषः अपेक्षावान् सः अनुतिष्ठति अनुष्ठानेन प्राप्तव्यः तावदेव मननम् इति किञ्चित् नास्ति मननं निदिध्यासनं विपरीतभावनानिवृत्त्यर्थम् एतत् सर्वं नास्ति अत्र तु इतोपि विशेषो वर्तते इति उच्यते भवेद् अयम् अवष्टम्भः अवष्टम्भो नाम अयं प्रश्नः अयं पूर्वपक्षः भवेद् अयम् अवष्टम्भः यदि इत्युक्ते न भवति इत्यर्थः यदि एवं स्यात् तर्हि अयम् अवष्टम्भः भवेत् परन्तु एवं नास्ति इति एवं रीत्या वाक्यशैली भवेद् अयम् अवष्टम्भः यदि प्रमाणान्तर अनवगाह्यः आगममात्रप्रमेयः अयमर्थः स्यात् अयम् अर्थः ब्रह्मरूपः पदार्थः अथवा ब्रह्मणो जगत्कारणत्वरूपः पदार्थः तदपि वक्तुं शक्यते ब्रह्मजगत्कारणत्वेन समन्वय अध्याये प्रतिपादितं द्वयमपि ब्रह्मरूपः पदार्थः यदि वेदान्तैकवेद्यः स्यात् प्रमाणान्तर अनवगाह्यः आगममात्रप्रमेयः अयमर्थः यदि स्यात् तर्हि भवदीयप्रश्नः उचितः स्यात् यथा अनुष्ठेयरूप इव धर्मः तर्हि इदं किं भाष्यकारैरुच्यते इति अस्माकम् इदानीं शङ्का भवति खलु औपनिषदं पुरुषं पृच्छामि इति उक्तम् इत्यादि श्रुतिम् उपपाद्य ब्रह्मणः आगमैकवेद्यत्वमेव अस्माकमपि सिद्धान्तः तर्हि इदानीं किमुच्यते इति शङ्का अस्ति तत्र आशयः स्पष्टीकर्तव्यः पश्यन्तु परिनिष्पन्नरूपं तु ब्रह्म अवगम्यते परिनिष्पन्ने च वस्तुनि प्रमाणान्तर अवकाशः अस्ति यथा पृथिव्यादिषु यथा च श्रुतीनां पश्यन्तु अयं विषयः जातः प्रमाणान्तर अवकाशः अस्ति इति प्रमाणान्तरस्य नाम प्रमाणान्तरेण न निर्णेतुं शक्यते तदन्यत् परन्तु प्रमाणान्तरस्य प्रवेशः अस्ति प्रवेशः अन्यः तत्कृतः निर्णयः अन्यः धर्मविषये तथा न प्रवेशः एव नास्ति प्रमाणान्तरस्य प्रवेशः एव नास्ति अत्र कथं प्रवेशः इत्युक्ते ब्रह्मतत्त्वं कीदृशं श्रुत्या उपपाद्यते अद्वितीयम् इति उपपाद्यते एवमेव ब्रह्मनिर्गुणम् एतावन्मात्रं न उच्यते अद्वितीयम् इति उच्यते द्वितीयं किञ्चित् आदाय तत् निराकृत्य तत्सम्बन्धनिराकरणपूर्वकं किञ्चित् तत्त्वम् उपस्थापयति एवञ्च अद्वितीयत्वं यद्यपि विशेषणं न अद्वितीयत्वोपलक्षितं ब्रह्मस्वरूपम् इति वक्तव्यम् अद्वितीयत्वविशिष्टं ब्रह्म बोध्यते इति न वक्तव्यं परन्तु अद्वितीयत्वादि उपलक्षितं ब्रह्म बोध्यते इति वक्तव्यं खलु अन्ततो गत्वा वेदान्तवाक्यैः तर्हि अद्वितीयत्वम् इत्यस्य अर्थः कः द्वितीयसम्बन्धरहितं द्वितीयसम्बन्धरहितम् इति यदा उच्यते तर्हि द्वितीयग्राही प्रत्यक्षं यद्वर्तते तस्य अवश्यं तत्र एवमेव तत् परिहर्तुं न शक्यते द्वितीयग्राहिणः प्रत्यक्षस्य गतिम् अनुक्त्वा तादृशप्रत्यक्षमूलकानां तर्काणां च गतिम् अनुक्त्वा इदं भवता श्रुत्यर्थनिर्णये एव न भवति इत्युच्यते निर्णीते आगमार्थे तत् सम्यक् परन्तु निर्णये एव अत्र अत्यन्तं शुद्धः न भवति यदा एतेषां प्रतितर्काणां द्वितीयस्य का गतिः इति वक्तव्यं एवमेव जगत्कारणत्वविषयेपि जगत्कारणत्वम् अस्यैव न तस्यैव इत्यादि ग्रहणाय अनेके तर्काः वर्तन्ते जगत्कारणत्वम् इति इदं यदा ब्रह्मणः उच्यते तत्रापि जगतः सर्वस्य कारणं किम् इति तु सामान्यतः अनुमानेन वा प्रत्यक्षेण वा ऊहितुं न शक्यते इति भाष्यकारैः पूर्वम् उक्तं सत्यं सम्यगेव जगतः किं कारणम् इति तु न ऊहितुं शक्यते अन्येन प्रमाणेन ऊहितुं शक्यते अनुमानेन न शक्यते प्रत्यक्षेण न दृश्यते एतत् सर्वं सम्यक् तस्मात् श्रुत्या एव अवगन्तव्यं श्रुत्या यद् जगत्कारणत्वेन उच्यते तदेव स्वीकर्तव्यम् इति परन्तु एवमेव भक्त्या स्वीकर्तुं न शक्यते यतोहि कारणत्वम् इति अयं पदार्थः लोकप्रसिद्धः कार्यकारणभावः नाम दण्डचक्रादिस्थलेपि अस्माभिः विचार्यमाणः पदार्थः कार्यकारणनामो नाम कः इति स च कार्यकारणभावः अदृष्टद्वारा यदि उच्यते तर्हि अदृष्टम् इति अस्माकं प्रमेयं न प्रत्यक्षादिप्रमेयं न इति कृत्वा तत्र स्वर्गकामो यजेता इत्यादि स्थले स्वर्गस्य तत्र
स्वर्गं प्रति यागस्य कारणत्वं किं तत्रापि अयं तर्कः किञ्चित् क्रियते एव अदृष्टं प्रकल्प्य खलु वक्तव्यं यदि अदृष्टं न प्रकल्प्येत तर्हि विरोध एव खलु एवञ्च कार्यकारणभावः इत्ययं पदार्थः लोकप्रसिद्धः तत्र लोकप्रसिद्धाः अनेके तर्काः तत्र वर्तन्ते इत्युक्ते एवमेवं यदि भवति तर्हि कार्यकारणभावः अस्ति यदि एवमेवं भवति तर्हि न भवति कार्यकारणभावस्थलीयाः अनेके नियमाः लोकप्रसिद्धाः तान् सर्वान् नियमान् उल्लङ्घ्य झटिति ब्रह्मैव जगत्कारणमित्युच्यते इति कथनमात्रेण अस्माभिः तत् स्वीकर्तुं न शक्यते एवञ्च अद्वितीयत्वांशे अद्वितीयं ब्रह्म यदा वेदान्तैः बोध्यते तत्र ब्रह्मस्वरूपम् इति एतदस्ति स्वरूपांशे तत् सत्यं ज्ञानम् अनन्तं ब्रह्म अस्ति तत्र तु अस्माभिः लोकविरोधः प्रष्टुं न शक्यते सत्यं ज्ञानम् अनन्तम् अस्तु तत्रस्थैः पदैः पदैकवाक्यतया यः अर्थः लभ्यते सः स्वीकर्तव्यो भवति तावदेव तावन्मात्रं न अनन्तम् इति यदा उच्यते अनन्तत्वम् उक्तं सत्यं ज्ञानमित्यस्तु अनन्तत्वविषये कथं परिच्छेदशून्यत्वम् उच्यते तर्हि त्रिविधपरिच्छेदशून्यत्वम् अद्वितीयत्वम् एतादृशश्रुतयः यदा ब्रह्मस्वरूपपर्यवसायिन्यः भवन्ति तत्र विशेषणांशे अन्येषां प्रमाणानामपि अवकाशस्तु वर्तते अवकाशो वर्तते इति कृत्वा तैः प्रमाणैरपि कश्चित् निर्णयः प्राप्यते इति न तैः प्रमाणैः निर्णयो न प्राप्यताम् श्रुत्या निर्णये कर्तव्ये विरोधं कर्तुं तु शक्नुवन्ति अन्ततो गत्वा सन्देहं वा आपादयितुं शक्नुवन्ति एवं प्रष्टुं ते आगन्तुं प्रभवन्ति एवं खलु तेषां अभिप्रायम् अवगत्य तत्र समाधानं कृत्वा एव इदं श्रुत्यर्थः किम् अनाविलः कर्तुं शक्यते अन्यथा श्रुत्यर्थः अनाविलः न कर्तुं शक्यते इति कृत्वा तत्र विचारस्य अवकाशो वर्तते यतोहि अनाविलं नाम किम् अप्रामाण्यज्ञान अनास्कन्तितः इति निश्शङ्कः अविलमित्युक्ते मालिन्यं निर्मलम् इति उच्यते खलु निर्मलं कर्तुं श्रुत्यर्थः निर्मलीकृतः एवं व्यवहाराः भवन्ति अस्तु परिनिष्पन्नं तु ब्रह्म अवगम्यते परिनिष्पन्ने च वस्तुनि प्रमाणान्तर अवकाशो वर्तते प्रमाणान्तरस्यापि प्रवेशः सम्भाव्यते अस्ति अवकाशः यथा पृथिव्यादिषु इति यथा च श्रुतीनां परस्परविरोधे सति एकवशेन इतरा नीयन्ते एवं प्रमाणान्तरविरोधेपि तद्वशेन श्रुतिर्नीयेत इति संभावना अस्ति बहुत्र प्रत्यक्षविरोधेन श्रुतिः अन्यथा नीयमाना दृश्यते यजमानप्रस्तरः इति श्रुतिः अन्यथा नीयते तत्र स्वार्थे तात्पर्यं नास्ति इति कृत्वा अन्यथा नीयते इति भवता उच्यते चेत् अत्रापि स्वार्थे तात्पर्यमस्ति वा न वा न तथा न अत्र तु स्वार्थे तात्पर्यमस्ति इति तात्पर्यलिङ्गैः निर्णीतम् इति भवता उच्यते तात्पर्यलिङ्गैः निर्णीतं नाम किं स्वतन्त्राः उपपत्तयः न परीक्षिताः उपपत्तिः इत्येकं तात्पर्यलिङ्गमस्ति तत्र श्रुत्यन्तर्गताः उपपत्तयः परीक्षिताः परन्तु स्वतन्त्राः उपपत्तयः एतावतापि न परीक्षिताः खलु तस्मात् सर्वाणि तात्पर्यलिङ्गानि न सङ्गृहीतानि इत्येव तत् किञ्चित् द्वेधा उपपत्तिः अस्ति तत् काश्चन उपपत्तयः परीक्षिताः इमाः अपि उपपत्तयः एव अवश्यम् अपेक्ष्यन्ते एवं तस्मात् उपपत्तिपरीक्षा अन्ततो गत्वा पूर्णा न जाता एतावतापि तत्र किं प्रथमाध्याये समन्वयाध्यायेन सम्भावना तु जाता अन्यानि सर्वाणि तात्पर्यलिङ्गानि यदा समन्वितानि भवन्ति तर्हि यत् समन्वयाध्याये प्रतिज्ञातं तत् तथैव भवितुमर्हति इति अस्ति तथा समबलसंशयो न भवति वा न वा एवं न भवितुमर्हति इत्येव यतः अन्यानि सर्वाणि तात्पर्यलिङ्गानि तत्र प्रतीयमानानि वर्तन्ते ब्रह्मणि तादृशे ब्रह्मणि नित्यशुद्धबुद्धमुक्तस्वभावे जगत्कारणे ब्रह्मणि तात्पर्यलिङ्गानि सर्वाणि समन्वगतानि उपपत्तिरपि सर्वथा न विचारिता जना अवशिष्टः स्वतन्त्रतर्कमूलाः उपपत्तयः अपि परीक्षणीयाः भवन्ति तदर्थम् इदानीं द्वितीयाध्यायारम्भः इति
तस्मात् निर्णीत इव अस्ति आगमार्थः इति स्थितिः। अतः द्वितीयाध्याये क्रियमाणोऽपि तर्कः न नाम व्यर्थो न इति। एकानुसारेण इतरः तत्र श्रुतीनां परस्परविरोधे सति किं क्रियते? एकवशेन इतरा नीयन्ते खलु। तात्पर्यवती श्रुतिः या काचन भवति तदनुसारेण अन्या श्रुतिः नीयते इति दृश्यते। तद्वत् नीयते नाम तदर्थः तथा परिवर्त्यते इत्येव। यथाश्रुतार्थं परित्यज्यापि तदनुसारेण अर्थो वर्ण्यते। एवं प्रमाणान्तरविरोधेपि तद्वशेन श्रुतिर्नीयेत इति सम्भावना अस्ति। प्रमाणान्तरविरोधेपि श्रुतिः तदनुसारेण नीयेत। दृष्टसाम्येन च अदृष्टमर्थं समर्थयन्ती श्रुतिः अनुभवस्य युक्तिः अनुभवस्य सन्निगृह्यते। विप्रकृष्यते तु श्रुतिः ऐतिह्यमात्रेण स्वार्थाभिधानात्। पश्यन्तु पुनः तर्कपरीक्षा अवश्यं कर्तव्या इत्यत्र युक्त्यन्तरं वदति। भोः श्रुत्या उक्तं स्वीक्रियतां, श्रुतौ तव विश्वासो नास्ति वा इति कथनमात्रेण कोऽपि न स्वीकरोति। किमर्थं नाम दृष्टसाम्येन च अदृष्टमर्थं समर्थयन्ती युक्तिः अनुभवस्य सन्निकृष्यते। युक्तिः अस्माकं इतोपि अस्माकं निकटे वर्तते, नैकट्यं भजते। यतोहि युक्तिर्नाम का? युक्तिर्नाम युक्तेर्लक्षणमेव उक्तं। दृष्टसाम्येन अदृष्टमर्थं समर्थयन्ती युक्तिः। दृष्टम् अनुसृत्य अदृष्टं नाम यत् न निर्णीतं तन्निर्णयाय प्रवर्तमानः तर्कः एव युक्तिशब्देन उच्यते। दृष्टम् अनुसृत्य, दृष्टम् अननुसृत्य च युक्तिः इति नोच्यते। तर्हि दृष्टम् अनुसृत्य नाम प्रत्यक्षानुभवम् अनुसृत्य, लोकानुभवम् अनुसृत्य, लोके एवमेव अनुभवः अस्माकम् एतावत्पर्यन्तं प्राप्तः अस्ति, तम् अनुभवम् अनुसृत्य अन्यत्रापि यदा कल्पनं क्रियते तर्हि तस्य युक्तिः इति नाम। सा युक्तिः अनुभवस्य सन्निकृष्यते। अनुभवेन निकटम्, अनुभवस्य निकटे वर्तते। कुतः? अनुभवम् अनुसृत्य खलु इयं कल्पना प्रवर्तते इति कृत्वा, अनुभवम् अनुसृत्य कल्पना इयं प्रवर्तते इति कृत्वा अनुभवेन सन्निकृष्टा भवति। श्रुतिस्तु तथा न। विप्रकृष्यते तु श्रुतिः ऐतिह्यमात्रेण स्वार्थाभिधानात्। ऐतिह्यमात्रेण इत्युक्ते अत्यन्तपरोक्षतया इति ऐतिह्यम् उच्यते खलु। ऐतिह्यम् उच्यते श्रुत्या इति न। लोके ऐतिह्यम् इति कदा व्यवहारः? तत्र किमपि प्रमाणं नास्ति, एवं श्रूयते ऐतिह्यस्य छाया वर्तते श्रुतेः इति। एवं खलु श्रूयते इति, तथा श्रूयते तावदेव। कः एवम् उक्तवान्? एवं न। तत्र महात्मनां सकाशे पृष्टे किं भवद्भिः एवं कुतः उच्यते? मया उच्यते च न, श्रुत्या उच्यते इति महात्मानः वदन्ति। श्रुतेः सकाशे पृच्छतु, श्रुतिर्वदति महात्मानः एवं वदन्ति इति, ब्रह्मवादिनो वदन्ति इति। एवं वर्तते स्थितिः। श्रुतेः सकाशे पृष्टे सति महात्मानः एवं वदन्ति इति श्रुतिर्वदति। तर्हि ब्रह्मवादिनः वदन्ति, तृणाचिकेताः वदन्ति, ये नस्तद्व्याचचक्षिरे। एवञ्च एवं श्रूयते इति रीत्या प्रमेयम् उपस्थापयति श्रुतिः। कोऽपि तत्र दायित्वं न स्वीकरोति। एवं श्रूयते इति दायित्वं नास्ति कस्यापि, एवम् उत्तरदायित्वं नास्ति। तस्मात् एवं श्रुतेरुपदेशः प्रतीयते, तदा अस्माकं तद् श्रुतिः वदतु अस्तु तावदेव, अस्माकम् अनुभवमूलिका नास्ति इयं। कस्यचित् अनुभवम् आदाय प्रवृत्तानि वाक्यानि न भवन्ति किल श्रुतिवाक्यानि अपौरुषेयत्वात्। लोके कस्यचित् पुरुषस्य वाक्ये कथं विश्वासो जायते? सः अनुभवपूर्वकं वदति इति मत्वा एव खलु। श्रुतिस्तु तथा कस्यचित् अनुभवमूलिका इत्युक्ते तेनैव अप्रामाण्यं प्रकारान्तरेण आगच्छति। तस्मात् तत्र परित्यज्य अपौरुषेयत्वात् प्रामाण्यं वक्तव्यमिति स्थिते इदानीं लोकरीत्या पश्यामश्चेत् तत्र एवं श्रूयते इति कथनमात्रेण अस्माकं तत्र एवं द्वेधा वर्तते। लौकिकवाक्येषु अनुभवमूलकत्वात् अस्माकं विश्वासः, श्रुतिवाक्येषु अपौरुषेयत्वात् विश्वासः कर्तव्यः। परन्तु लौकिकवासनावतां
अपौरुषेयत्वादेव केषाञ्चित् विश्वासः हन्यते इत्यपि लोके दृश्यते मया बहुवारं दृष्टम् अपौरुषेयम् इत्युक्ते बहूनां विश्वासः नश्यति सामान्यजनानाम् अव्युत्पन्नानाम् एवं वर्तते प्राचीनकाले ऋषयः स्वयम् अनुभूय उक्तवन्तः इत्युक्ते तेषां विश्वासो भवति एवमेव लोके अव्युत्पन्नानां तथैव ऋषयः सम्यक् साक्षात्कृत्य ब्रह्मतत्त्वं संशयो मास्तु इत्थमेव इति तैः उपदिष्टम् इत्युक्ते ओ तर्हि विश्वासः कर्तव्यः स्वर्गं गत्वा यागं कृत्वा स्वर्गं गत्वा उपदिष्टवन्तः स्वानुभवम् उपदिष्टवन्तः स्वर्गकामो यजेत इत्येवम् उच्यते चेत् अव्युत्पन्नानां विश्वासः जायते एवमेव लोके तमेव अंशं स्वीकृत्य वदति युक्तिस्तु अनुभवेन सन्निगृह्यते विप्रकृष्यते तु श्रुतिः ऐतिह्यमात्रेण स्वार्थाभिधानात् अनुभवावसानञ्च ब्रह्मविज्ञानम् अविद्यायाः निवर्तकं मोक्षसाधनं च दृष्टफलतया इष्यते इति मोक्षसाधनं ब्रह्मविज्ञानम् अदृष्टद्वारा मोक्षं जनयति अविद्यां निवर्तयति इति न वदामः दृष्टविधया खलु तर्हि दृष्टद्वारा कार्यकारणभावम् उपदिशन्ति वेदान्तवाक्यानि इति ज्ञायते न तु अदृष्टद्वारा साध्यसाधनभावम् उपदिशति तस्मात् तत्र अपि च अनुभवावसानं ब्रह्मविज्ञानं धर्मविज्ञानं तथा न धर्मविज्ञानम् अनुभवावसानं न धर्मः अनुभूयते वा धर्मविधायकानि वाक्यानि बहुवारं परिशील्यमानेपि धर्मो न अनुभूयते अतः अनुभवावसानं न धर्मविज्ञानं ब्रह्मविज्ञानं तु तथा वर्तते इति कृत्वा अविद्यायाः ब्रह्मविज्ञानम् अविद्यायाः निवर्तकं मोक्षसाधनं च दृष्टफलतया इष्यते अदृष्टं श्रुतिरपि श्रोतव्यो मन्तव्यः इति श्रवणं व्यतिरेकेण मननं विदधति तर्कमप्यत्र आदर्तव्यं दर्शयति तर्कः विफलः प्रयोजनं नास्ति इति न वक्तव्यं श्रुतिरपि तर्कं दर्शयति श्रवणं व्यतिरेकेण मननं दर्शयन्ति विदधति इति वस्तुगत्या श्रवणमपि तर्क एव श्रवणं नाम एवमेव श्रवणं भक्त्या श्रवणम् इति बहुभिः चिन्तितमस्ति महात्मनां मुखात् सत्सङ्गे गत्वा उपविश्य श्रवणं पुनः पुनः श्रोतव्यम् एवं न श्रवणं नाम किञ्चित् तार्किको व्यापारः अपेक्षते तावदेव तत् यथाशक्ति क्रियते एव तत्रापि तदेव कोऽपि केवलं शृणोति इत्युक्त्वा किञ्चित् प्रयोजनमस्ति वा तथा नास्ति खलु अतः श्रवणम् एकः तर्कः तद्व्यतिरेकेण तर्कान्तरं प्रदर्शयति मननम् इति सोऽपि तर्क एव तर्हि श्रोतव्यो मन्तव्यः इति श्रवणं व्यतिरेकेण मननं विदधति तर्कमप्यत्र आदर्तव्यम् अत्र स्वतन्त्रतर्कः मननं स्वतन्त्रतर्केण जायमानस्य विरोधस्य परिहारार्थं विचारः मननं प्रायेण स्वतन्त्रतर्क एव तर्कशब्देन उच्यते इति कृत्वा तर्कः इति अत्र मननाभिप्रायेण अत्र तर्कशब्दः प्रयुक्तः तर्कमप्यत्र आदर्तव्यं दर्शयति अतः तर्कनिमित्तः पुनराक्षेपः क्रियते न विलक्षणत्वादस्य तस्मात् अयम् आक्षेपः अस्माभिः किम् अभिमुखीकर्तव्यः आक्षेपः मया न परिहर्तव्यः इति न आक्षेपः परिहर्तव्यः एव तत्र कुसुमाञ्जलिः वर्तते खलु उदयनाचार्यग्रन्थः तत्र किम् उपासनैव क्रियते श्रवणानन्तरागता इत्युक्तम् अस्माभिः ईश्वरस्य निर्णयाय अयम् अनुमानप्रयोगः यः क्रियते तद्विषये यः विचारः अस्मिन् ग्रन्थे प्रदर्श्यते सः भगवद्विषये उपासनैव इति कीदृशी उपासना इत्युक्ते श्रवणानन्तरागता मननापरपर्याया उपासना इयम् अस्माभिः क्रियमाणा वर्तते इति तैः उक्तं श्रवणानन्तरागता इदानीम् अधिकरणे प्रविशामः एवञ्च अवतारिका दत्ता यथा बहूनां विचारः अस्ति वेदान्तिनां तर्कस्य अपेक्षा नास्ति इति तथा न इति भाष्यकारैरेव उक्तम् इदानीं तर्हि तर्कः श्रोतव्यः परिहर्तव्यश्च तत्र वेदान्त अन्तर्गतानां तर्काणां विषये एव अस्माभिः चर्चा कर्तव्या स्वतन्त्रतर्कैः मनः न कलुषीकर्तव्यं स्वतन्त्रतर्केषु न प्रवेष्टव्यं तर्कोपि न पठनीयः तर्कशास्त्रमपि न पठनीयमिति वदन्ति खलु तर्कः कर्तव्यश्चेत् तत्र विचारः कर्तव्यश्चेत् सर्वं पठनीयं भविष्यति श्रुतिमतस्तर्कोऽनुसन्धीयताम् इति तत्र उपदेशपञ्चके वर्तते
श्रुतिसम्मतस्तर्कः श्रुतिसम्मतत्वं नाम द्वेधा श्रुतौ एव उक्तत्वात् श्रुतिसम्मतत्वं तावन्मात्रं न श्रुत्युक्तसिद्धान्तस्य विरोधपरिहाराय क्रियमाणोऽपि तर्कः श्रुतिसम्मतस्तर्क एव यदा तर्कनिमित्तः आक्षेपः तर्केणैव परिहर्तव्यः प्रतितर्केण परिहर्तव्यः सः आक्षेपः एवं खलु तर्कनिमित्तस्य आक्षेपस्य परिहाराय अयम् आक्षेपो न कर्तव्यः एवं श्रुतेः एवं श्रुत्या उक्तम् इति वक्तुं शक्यते वा न शक्यते तर्हि तर्कनिमित्तानाम् आक्षेपाणां परिहाराय प्रतितर्कः कर्तव्यः यद्येवं स्यात् तर्हि एवं स्यात् इति तं प्रत्यपि तर्कः कर्तव्यः तर्हि तर्कः कथं योजनीयः इति कथम् अवगन्तव्यं तत् शास्त्रान्तरात् अवगत्य आगन्तव्यं तर्कः कथं कर्तव्यः आपादकभावः कथं भवेत् आपाद्यापादकयोः व्याप्तिरपेक्षते वा न वा इत्यादि विचाराः तत्र तर्कस्य पञ्चाङ्गानि भवन्ति सर्वम् अवगत्य आगन्तव्यम् अन्यथा तर्कोऽपि कर्तुं न शक्यते तस्मात् तर्कनिमित्तस्य आक्षेपस्य परिहाराय महान् विचारः अपेक्षते यदुक्तं चेतनं ब्रह्म जगतः कारणं प्रकृतिरिति च प्रकृतिरिति तन्न उपपद्यते साक्षात् तत्रैव इदानीम् आक्षेपः क्रियते ब्रह्म जगतः कारणं चेतनं ब्रह्म जगतः कारणं प्रकृतिरिति कीदृशं कारणं तत् प्रकृतिरूपं कारणम् उपादानकारणम् इति यदुक्तं तदुपरि इदानीम् आक्षेपः तन्न उपपद्यते कस्मात् विलक्षणत्वात् सामान्यप्रश्नः प्रसिद्धः एव प्रश्नः अस्य विकारस्य प्रकृत्याः अस्य ब्रह्मणः विकारः यः वर्तते प्रकृतिः तस्याः विलक्षणत्वात् इदं हि ब्रह्मकार्यत्वेन अभिप्रयमाणं जगत् ब्रह्मविलक्षणम् अचेतनम् अशुद्धं च दृश्यते ब्रह्म च जगद्विलक्षणं चेतनं शुद्धं च दृश्यते न च विलक्षणत्वे प्रकृतिविकारभावो दृष्टः तावदेव तथा मास्तु विकारस्य प्रकृत्या सह विलक्षणत्वात् अस्य विकारस्य विकारशब्देन कार्यं प्रकृतित्वेन किम् उच्यते भवता ब्रह्म कारणम् अस्य विकारस्य प्रकृत्याः अपेक्षया अस्य विकारस्य विलक्षणत्वात् आम् आम् अस्य जगतः प्रकृत्याः सकाशात् इति पञ्चमी प्रकृत्याः सकाशात् उपादान उपादेय भाव वक्तव्यश्चेत् अत्यन्तविलक्षणयोः उपादान उपादेय भावो न सङ्गच्छते ब्रह्म तु नित्यं शुद्धं चेतनं वर्तते प्रपञ्चस्तु जडः अनयोः कथम् उपादान उपादेय भावः इति ब्रह्म च जगद्विलक्षणं चेतनं शुद्धं च श्रूयते न च विलक्षणत्वे प्रकृतिविकारभावो दृष्टः न हि रुचकादयो विकाराः मृत्प्रकृतिकाः भवन्ति शरावादयो वा सुवर्णप्रकृतिकाः सुवर्णेन शरावः कर्तुं न शक्यते एवञ्च मृदैव मृदन्विता विकाराः क्रियन्ते सुवर्णेन च सुवर्णान्विताः मृदैव मृदा मृत्पदार्थेन मृदन्विता एव विकाराः क्रियन्ते सुवर्णेन सुवर्णान्विता एव आभरणादयः क्रियन्ते न तु घटादयः इति तथा इदमपि जगत् अचेतनं सुखदुःखमोहान्वितं सत् अचेतनस्यैव सुखदुःखमोहात्मकस्य कारणस्य कार्यं भवितुमर्हति सांख्य पृच्छति ईक्षत्यधिकरणे किं समाहितम् ईक्षत्यधिकरणे किं समाहितं श्रुतिः एवं न वदति इत्येव समाहितम् अस्य आक्षेपस्य परिहारो न कृतः सुखदुःखमोहात्मकस्य जगतः तर्कस्य सत्यम् अनुमानस्य खण्डनं किं कृतं श्रुतिविरोधात् इत्येव खण्डनं कृतं प्रपञ्चस्य त्रिगुणात्मकस्य प्रपञ्चस्य उपादानकारणमपि त्रिगुणात्मकमेव भवितुमर्हति इति अनुमीयते तस्मात् त्रिगुणात्मकम् अचेतनप्रधानमेव जगतः कारणम् इति अनुमानं तेन प्रदर्श्यते इदम् अनुमानं खण्डितं वा खण्डितं कथं खण्डितम् इत्युक्ते
श्रुतिबाधो वर्तते श्रुतिः एवं चेतनस्यैव जगत्कारणत्वं वदति तावदेव चेतनस्य उपादानत्वं कथम् इति निरूपितं वा न निरूपितं प्रकृत्यधिकरणे पुनः प्रकृतिश्च प्रतिज्ञादृष्टान्तानुपरोधात् इत्यत्र प्रकृतिश्च इत्युक्तं कथं प्रकृतिश्च अन्यथा यदि जगतः ब्रह्म जगतः उपादानकारणमिति न अङ्गीक्रियेत तर्हि अनेकासां श्रुतीनां विरोधो भविष्यति एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा उपपादयितुं न शक्येत एतत् सर्वं श्रुत्यन्तर्गततर्कः इदमेव मया उक्तं श्रुतितात्पर्यनिर्णयाय श्रुतिमेव आदाय केचन तर्काः कृताः अयं न स्वतन्त्रतर्कः इदानीं किमुच्यते भोः अस्तु श्रुतिः तथैव वदति इति मया अवगतं कथम् एतत् उपपद्यते उपपत्तिः का अत्यन्तविलक्षणयोः उपादान उपादेय भावः कुत्रचित् दृष्टो वा दृष्टानुसारेण अदृष्टमर्थं कल्पयन्ती युक्तिः युक्तिः वक्तव्या युक्तिरेव नास्ति इति स्थिते श्रुत्युक्तमत्वमात्रेण कथं ग्रहीतुं शक्यते असम्भावना तथैव तिष्ठति तस्मात् पुनः प्रश्नः तस्मात् ईक्षत्यधिकरणे निर्णीतं पुनः इति न निर्णीतं श्रुतितात्पर्यं तथा अस्ति इति उक्तं तावदेव तावदेव ऐक्षता इति खलु वदति ईक्षणं चेतनस्य धर्मः अचेतनप्रधानं चेतनं नास्ति अचेतनप्रधानस्य चेतनत्वाभावादेव इयं श्रुतिः अचेतनप्रधानपरा इति वक्तुं न शक्यते तावदेव ईक्षत्यधिकरणं जातम् इदानीं तथा न इदानीं तु लोकरीत्या पृच्छ्यते भवता श्रुत्यभिप्रायः उच्यतां परन्तु लोके कथम् इदं कः शृणुयात् तव मतम् इति सामान्यतः तर्कमादाय पृच्छति तथा इदमपि जगत् अचेतनं सुखदुःखमोहान्वितं सत् अचेतनस्यैव सुखदुःखमोहात्मकस्य कारणस्य कार्यं भवितुमर्हति न विलक्षणस्य ब्रह्मणः ब्रह्मविलक्षणत्वञ्चास्य जगतः अशुद्ध्यचेतनत्वदर्शनादवगन्तव्यम् श्रुत्यर्थं वदति श्रुत्यर्थं न सूत्रार्थं वदति न विलक्षणत्वादस्य श्रुतौ अंशद्वयं श्रुतौ न क्षम्यतां सूत्रे अंशद्वयं न विलक्षणत्वादस्य इति एकः भागः तथात्वञ्च शब्दात् इति अपरः भागः न विलक्षणत्वादस्य इत्यनेन अस्य जगतः विलक्षणत्वात् ब्रह्मविलक्षणत्वात् ब्रह्मप्रकृतिकत्वं न सम्भवति न इत्युक्ते कार्यकारणभावो न उपादानोपादेयभावो न घटते ब्रह्मविलक्षणत्वञ्च अस्य जगतः ब्रह्मविलक्षणत्वं कथम् अवगतम् अशुद्ध्य अचेतनत्वदर्शनात् अवगन्तव्यं प्रपञ्चे अशुद्धत्वं वर्तते अचेतनत्वं वर्तते अशुद्धत्वं नाम किं शुद्धत्वम् इत्यस्य विपरीतं शुद्धम् इत्यस्य निर्धर्मकम् इत्यर्थः अतः सधर्मकम् इत्येव इदानीम् अशुद्धम् इत्यस्य सधर्मकम् इत्यर्थः अशुद्धत्वं दृश्यते अचेतनत्वं दृश्यते तस्मात् अवगन्तव्यम् अशुद्धं हि इदं जगत् सुखदुःखमोहात्मकतया प्रीतिपरितापविषादादिहेतुत्वात् स्वर्गनरकाद्युच्चावच प्रपञ्चत्वाच्च अनेकधर्मवत्वादित्यत्रैव तात्पर्यं सुखदुःखमोहात्मकं वर्तते सुखदुःखमोहात्मकत्वे किं प्रमाणं प्रीतिपरितापविषादादिहेतुत्वं प्रीतिं जनयति इति कृत्वा सुखात्मकं प्रीतिस्तु सुखस्यैव अन्ततो गत्वा तथा सांख्यस्य मतं तथा अस्ति पश्यन्तु सुखदुःखमोहात्मकं जगत् इति कथं सुखदुःखमोहात्मकम् इति शब्दप्रयोगः सुखदुःखमोहवत् इति न सुखदुःखमोहात्मकम् एवं वर्तते सांख्यस्य कल्पनं यतोहि प्रीतिहेतुत्वम् अन्ततो गत्वा सुखस्य खलु द्वेषहेतुत्वम् अन्ततो गत्वा दुःखस्य मोहहेतुत्वं विषादहेतु किं मोहहेतुत्वं विषादस्य विषादः इति किञ्चित् परितापापेक्षया विलक्षणपदार्थः अज्ञानं तथा वक्तव्यमस्ति एवञ्च अन्ततो गत्वा तदात्मकम् इति तस्य व्यवहारः अस्ति
सत्त्वरजस्तमो गुणात्मकं सत्त्वगुणः इत्युक्ते सुखात्मकः धर्मधर्मिभावोऽपि न विवक्षितः तदात्मकत्वं तस्य सांख्यमते अस्ति तदनुसारेण पंक्तिः लिखिता सुखदुःखमोहात्मकतया प्रीतिपरितापविषाद आदिहेतुत्वात् प्रपञ्चः प्रीतिहेतुः प्रपञ्चः सुखात्मकः प्रीतिहेतुत्वात् प्रपञ्चः दुःखात्मकः परितापहेतुत्वात् एवं रूपेण कल्पनीयम् अनन्तरं सुखात्मकत्वात् सत्त्वगुणात्मकः दुःखात्मकत्वात् रजोगुणात्मकः एवं रीत्या अनुमानं प्रवर्तते स्वर्गनरकाद्युच्चावच प्रपञ्चत्वाच्च उच्चावचरूपेण विस्तृतत्वात् जगत् अचेतनं च इदं जगत् चेतनं प्रति कार्यकरणभावेन उपकरणभावेन उपगमात् चेतनं प्रति उपकरणभावेन वर्तते चेत् तद् अचेतनम् इति नियमः यत् चेतनं प्रति उपकरणं चेतनं प्रति उपकारकं तद् अचेतनमेव इति नियमो वर्तते चेतनान्तरं चेतनस्य न उपकरोति अन्यपुरुषः अन्यस्य कृते उपकरोति इत्युक्ते अन्यस्य पुरुषस्य चेतनांशः न तस्य अचेतनशरीरादिकमेव खलु उपकरोति केवलम् आत्ममात्रम् उपकरोति वा केवलः आत्मा अन्यस्य उपकरोति वा नास्ति सः केवलः आत्मा न उपकरोति भवान् मम कृते उपकारं करोति इत्युक्ते शरीराद्यंशेन खलु उपकारं करोति न तु केवलं चैतन्यांशेन न उपकारं कर्तुं नैव कर्तुं शक्नोति तस्मात् अयं नियमो वर्तते सङ्घातपरार्थत्वन्याये एव सङ्घातः सर्वोऽपि अचेतनः चेतनार्थः अस्य विपरीतं यदा पश्यामः तर्हि चेतनस्य कृते यद् उपकरोति तद् अचेतनम् इति नियमः अचेतनं यदर्थं तत् चेतनं चेतनस्य अचेतनेन उपकार्यं चेतनमेव अन्ततो गत्वा चक्रं यानस्य कृते उपकरोति खलु इति न प्रष्टव्यं तर्हि चक्रम् इत्येकं सङ्घातपदार्थः चक्रं सङ्घातपदार्थः यानस्य कृते उपकरोति तदपि यानं किमर्थं तर्हि कः अभिप्रायः सङ्घातपरार्थत्वात् इत्युक्ते परशब्देन भोक्ता ग्राह्यः सङ्घातः भोक्तृर्थः सर्वोऽपि सङ्घातः भोक्तुः कृते इत्यर्थः यानं न भोक्ता न भोक्तृ चक्रस्य भोक्तृ यानं नास्ति किन्तु चालकः अथवा तत्र गन्ता एवं खलु तस्मात् सङ्घातपरार्थत्वन्यायस्य विपरीतम् इदमुच्यते सङ्घातस्य परार्थत्वं भोक्तृर्थत्वं निर्णीतं चेत् भोक्तुकृते यद् उपकारकं तत् सर्वोऽपि सङ्घातः अचेतनः इत्यपि निर्णीतम् इति अचेतनं चेदं जगत् चेतनं प्रति कार्यकरणभावेन उपकरणभावोपगमात् न हि साम्ये सति उपकार्योपकारकभावो भवति तत्र साम्यं न वक्तव्यं चेतनाचेतनयोः कथमपि साम्यं न वक्तव्यं यदि साम्यम् उच्येत तर्हि उपकार्योपकारकभावो न सङ्गच्छते लोकेपि तथैव अस्ति समयोः उपकार्योपकारकभावो नास्ति गुणानां तु परार्थत्वात् इत्युच्यते खलु असम्बन्धः समत्वात् स्यात् समानाम् उपकार्योपकारकभावो नास्ति कश्चित् उपकार्योपकारकभावो दृष्टश्चेत् तस्मिन् अंशे असमत्वं कल्पनीयम् उपकार्यस्तु न्यूनः उपकारकः उत्कृष्टः इत्येव न अस्तु एवम् अस्तु यः उपकारं करोति शब्दे क्लेशः यः उपकारं करोति सः उत्कृष्टः यः उपकारं स्वीकरोति सः अपकृष्टः तस्मिन् अंशे प्रभुः न भृत्यः प्रभोः कृते उपकारं करोति इत्युच्यते चेत् कः उत्कृष्टः इति न वक्तव्यं तस्मिन् अंशे भृत्यः उत्कृष्टः आम् कुतः यतः सः अंशः तेन कर्तुं न शक्यते अस्य साहाय्येन मया स्वीकृतम् इत्येव तत् असमत्वम् आगतं लोके तथा व्यवहारो नास्ति इत्युक्ते लोके यः धनं ददाति सः उत्कृष्टः इति लोके उत्सर्गः कश्चन आगतः तस्मिन् अपरः विनयं प्रदर्शयति इति तदन्यत् कारणान्तरवशात् तथा परन्तु द्वेथापि व्यवहारो भवति उत्कृष्टत्वम् अपकृष्टत्वम् इति न चिन्तयतु तद्विषये प्रकारान्तरेण उत्कृष्टत्वम् अन्यस्य स्यात् तदन्यत् सः अन्यविषयः परन्तु एतावत् निर्णयं कुर्मः असमत्वम् अपेक्षते उपकार्योपकारकभावस्थले तत् कस्य उत्कृष्टत्वं कस्य अपकृष्टत्वम् इति कया विवक्षया इति वक्तव्यं तावदेव
कयाचित् विवक्षया उभयोरपि वक्तुं शक्येत इत्येव मया तदर्थम् उक्तम्। एवञ्च उपकार्योपकारकभावनिरूपणाय असमत्वं वक्तव्यं। प्रकृते चेतन अचेतनयोः उपकार्योपकारकभावो वक्तव्यः, तर्हि असमत्वम् आगतम्। असमत्वे स्वीकृते प्रकृतिविकारभावो न सङ्गच्छते, उपादानोपादेय भावो न भवति। उपादानोपादेय भावस्तु समयोरेव, विषमयोस्तु न। प्रकृते तु ब्रह्मणः जगदुपादानत्वं यदि वक्तव्यं तर्हि समत्वं वक्तव्यं। समत्वे सति चेतनाचेतनयोर्यः लोकदृष्टः उपकार्योपकारकभावः सः न स्यात्। एकः तर्कः, एवमेव तर्कः, तर्कस्य रीतिः इयमेव। उपकार्योपकारकभावो न स्यात्, न हि प्रदीपौ परस्परस्य उपकुरुतः। प्रदीपौ अत्रापि एकः दीपः तत्रापि एकः दीपः, अयं दीपः तस्य दीपस्य कृते उपकरोति इति नास्ति, कुतः समत्वादेव। ननु चेतनमपि कार्यकरणं स्वामिभृत्यन्यायेन भोक्तुरुपकरिष्यति इति। चेतनं कार्यकरणम् अस्माकं शरीरादिकं कार्यञ्च करणञ्च अनयोः समाहारः कार्यकरणम्। इदं चेतनं खलु, चेतनं कार्यकरणम्। इदं च चेतनमपि कार्यकरणं स्वामिभृत्यन्यायेन भोक्तुरुपकरिष्यति। कश्चित् भृत्यः कश्चित् स्वामी परस्परम् उपकरिष्यति। भृत्यस्य कार्यकरणं स्वामिनः उपकरिष्यति, स्वामिनः कार्यकरणं कदाचित् भृत्यस्य उपकरिष्यति इति चेत् खण्डयति। न, स्वामिभृत्योरपि अचेतनांशस्यैव चेतनं प्रत्युपकारकत्वात्। अस्य अर्थः एव मया व्याख्यातः इदानीम्। अचेतनांशस्यैव उपकारकत्वं, न तु चेतनांशस्य। यो ह्येकस्य चेतनस्य परिग्रहो बुद्ध्यादिः अचेतनभागः स एव अन्यस्य चेतनस्य उपकरोति, न तु स्वयमेव चेतनः चेतनान्तरस्य उपकरोति अपकरोति वा इति। यो ह्येकस्य चेतनस्य परिग्रहः, परिग्रहो नाम सामग्री, तत्र उपकारकरणाय तेन किं क्रियते, शरीरादिकं व्याप्रियते तावदेव। यो ह्येकस्य चेतनस्य परिग्रहः बुद्ध्यादिः अचेतनभागः, कश्चित् बुद्ध्या उपकरोति, कश्चित् शरीरेण उपकरोति, सर्वं लोके दृश्यते। तत्र बुद्धिर्वा शरीरं वा सर्वोपि अचेतनभागः। अचेतनभागः स एव अन्यस्य चेतनस्य उपकरोति, न तु स्वयमेव चेतनः चेतनान्तरस्य उपकरोति अपकरोति वा। न उपकरोति नापि अपकरोति। निरतिशयतया हि अकर्तारश्चेतनाः इति साङ्ख्या मन्यन्ते। निरतिशयाः हि अकर्तारश्चेतनाः। साङ्ख्यमते आत्मनः उच्चावचभावो नास्ति, अतिशयो नास्ति, असङ्गत्वात्। अकर्तारश्च, कर्तारो न भवन्ति, कर्तृत्वम् आत्मनि नास्ति इति साङ्ख्या मन्यन्ते। तस्मात् अचेतनं कार्यकरणम्। कार्यकरणं कार्यत्वं वा कार्यकरणं नाम शरीरं वा इन्द्रियं वा बुद्धिर्वा यत्किमपि भवति तद् अचेतनम्। अचेतनम् इत्युक्ते उपकारकत्वम् अचेतनत्वेन रूपेण उपकारकत्वम् उपकारकतावच्छेदकं चेतनत्वं न इति। अचेतनांशेनैव अचेतनत्वेन रूपेणैव तद् उपकारकं भवति। चेतनसम्बन्धस्तु अपेक्षते, तदस्तु चेतनसम्बन्धः अपेक्षताम्, परन्तु अचेतनत्वेन रूपेणैव तस्य उपकारकत्वम् इति। तस्माद् अचेतनं कार्यकरणं न च काष्ठलोष्टादीनां चेतनत्वे किञ्चित् प्रमाणमस्ति। कश्चित् मध्ये पृच्छेत्, भोः सर्वं जगत् चेतनं भवतु, काष्ठलोष्टादिकमपि चेतनमेव इति कश्चित् चिन्तयेत्, तं प्रति उच्यते प्रमाणं नास्ति, प्रमाणं वक्तव्यं। काष्ठलोष्टादीनां मृत्पाषाणादीनां चेतनत्वं नास्ति इति त्वया कथम् अवगम्यते इति कश्चित् पृच्छेत् खलु, तर्कं कुर्यात्, तदपि चेतनं स्यात् इति। अहं न जानामि, परन्तु त्वया कथम् अवगतं चेतनत्वमस्ति इति, तं प्रति प्रष्टव्यं। मया तत् चेतनं न इति न अवगतं। काष्ठलोष्टादिकं चेतनं न इति मया न अवगम्यते, परन्तु चेतनम् इति भवता अवगतमिति वक्तव्यं खलु, तत् कथं? काष्ठलोष्टादिकं चेतनम् इति भवता कथम् अवगतं? मया कथम् अवगतम् इति न इति कथं त्वया अवगतम् इति सः पृच्छेत् चेत् मया तत्र अचेतनत्वे प्रमाणं न वक्तव्यं, चेतनत्वे प्रमाणाभावे अचेतनत्वमेव
प्राप्तं मम सकाशे किं प्रमाणमिति पृष्टे अनुपयोग्यानुपलब्धिरेव यदि चेतनं स्यात् तर्हि चेतनस्य लिङ्गं किञ्चित् प्रदर्शनीयं खलु चेतनस्य लिङ्गं यदि किमपि नास्ति तर्हि अचेतनम् इत्येव तस्मात् अचेतनत्वे अन्यत् प्रमाणं नापेक्षते चेतनत्वनिर्णयाय यानि प्रमाणानि तेषां प्रमाणानां तत्र व्यापारो नास्ति चेत् अचेतनम् इत्येव इयमेव योग्यानुपलब्धिः इत्युच्यते न च काष्ठ इत्युक्ते योग्यानुपलब्धिरतिरिक्तं प्रमाणं परन्तु योग्यानुपलब्धिः कथं प्रवर्तते प्रतियोगिनः ग्रहणाय अपेक्षितसामग्री प्रतियोग्यधीनस्थितिकं च यत् कारणं तद्विहाय अन्यत् सर्वं यदि सज्जं दृष्टसामग्री अदृष्टं न वक्तव्यं दृष्टसामग्री सर्वापि सज्जा भवति तदानीं प्रतियोगी नोपलभ्यते इत्यस्य कारणं किं प्रतियोगी नास्ति इत्येव कारणं योग्यता नाम सामग्रीमत्वम् इति लिखन्ति मीमांसाग्रन्थेषु कुत्रचित् लिख्यते शास्त्रदीपिकायामेव अस्ति योग्यता नाम सामग्रीमत्वम् इत्यस्य परिष्कारः अपेक्षते प्रतियोगी तदधीनस्थितिकारणं विहाय अन्यदृष्टसामग्री सम्पन्नत्वम् अन्यानि यानि दृष्टकारणानि तद्वत्वं योग्यता तद्वत्वम् अस्ति तस्यां दशायां यः प्रतियोग्य अनुपलब्धः सः प्रतियोग्यभावस्य निर्णायकः इति किमर्थं तथा वक्तव्यम् इत्युक्ते प्रतियोगी यदि अस्ति तर्हि प्रतियोगी दृश्येत प्रतियोगी नास्ति प्रतियोग्यधीनस्थितिकं च यत्किञ्चित् कारणं तदपि न भवति तत् किमर्थं वक्तव्यं घटो नास्ति प्रतियोगिनं विहाय अन्यत् सर्वं तत्र वर्तते इति सामान्यतः उच्यते चेत् कः क्लेशः घटो नास्ति घटेन सह चक्षुसन्निकर्षः अस्ति वा चक्षुसन्निकर्षोऽपि नास्ति खलु परन्तु भवता उक्तं प्रतियोगिनं विहाय अन्यानि सर्वाणि कारणानि तत्र सज्जानि इत्युच्यते चेत् न भवति प्रतियोगी सन्निकर्षो नास्ति खलु इति पृच्छेत् सन्निकर्षोऽपि व्यापारः कारणं अतः किं वक्तव्यं प्रतियोगी तदधीनस्थितिकानि सर्वाणि कारणानि प्रतियोगी प्रतियोगिनं तदधीनस्थितिकं च यत् कारणं तद्विहाय अन्यानि कारणानि इति एवं वक्तव्यम् अवगतं खलु सन्निकर्षस्तु प्रतियोग्यधीनस्थितिकः अन्यथा न शक्यते सन्निकर्षो न भवति अतः सन्निकर्षो निरूपणीयश्चेत् प्रतियोगिनः अपेक्षा वर्तते एवञ्च प्रतियोगिनं तदधीनस्थितिकं च यत् कारणं तद्विहाय अन्यानि सर्वाणि दृष्टकारणानि तदपि वक्तव्यं तद्वत्वं यत्र अस्ति तत्र प्रतियोगी नोपलभ्यते चेत् एवम् इति तर्हि चेतनत्वं नास्ति इति कथं निश्चितम् इत्युक्ते काष्ठलोष्टादीनां चेतनत्वग्राहकं यत्किञ्चित् सामग्री सः वर्तते चेदपि चेतनत्वं नोपलभ्यते प्रसिद्धश्चायं चेतनाचेतनविभागः लोके तस्मात् ब्रह्मविलक्षणत्वात् नेदं जगद्ब्रह्मप्रकृतिकम् अत्र समापयामः इदं बहु न वक्तव्यमस्ति इति चेतनाचेतनविभागस्तु लोके प्रसिद्धो वर्तते तस्मात् काष्ठलोष्टादिकमपि चेतनमेव इति तर्कस्तु नावश्यकः लोके सर्वोपि चेतनाचेतनविभागं प्रायेण अङ्गीकरोत्येव अतः प्रसिद्धश्चायं चेतनाचेतनविभागो लोके तस्मादिति कुत्र निगमनम् इत्युक्ते चेतनाचेतनकृतं चेतनत्व अचेतनत्वकृतं महद्वैलक्षण्यम् अन्ततो गत्वा प्रपञ्चस्य ब्रह्मणश्च वर्तते यत्किञ्चित् वैलक्षण्यं चेत् सह्यते परन्तु महद्वैलक्षण्यमिदमस्ति प्रपञ्चस्य ब्रह्मणश्च तस्मात् ब्रह्मैव प्रपञ्चस्य जडस्य प्रपञ्चस्य चेतनं ब्रह्म उपादानकारणम् इत्युच्यते चेत् तदस्माभिः अत्यन्तं युक्तिविरुद्धम् अस्माकं भाति अतः श्रुत्युक्तमपि तत् निर्णेतुं न शक्यते तस्मात् ब्रह्मविलक्षणत्वात् नेदं जगत् ब्रह्मप्रकृतिकम् एवञ्च यदि इदं जगत् ब्रह्मप्रकृतिकं स्यात् तर्हि ब्रह्मविलक्षणं न स्यात् इति तर्कः तस्मात् नेदं जगत् ब्रह्मप्रकृतिकम् इति पूर्वपक्षिणां निगमनं जातम् ओम
समीचीनम्